निवन्दते स्थायूनां पदये नमो नमो विचैनवे जनायारण्यानां पदये नमो नमः सृगाविद्योतिधातुं सद्योष्पदां पदये नमो नमो सद्यो नक्तञ्चरद्यो प्रदुदानां पदये नमो नमः उष्णीषणे गिरिजराजकुलिञ्जानां पदये नमो नमः ईश्वरभ्यो नादिभ्यस्तभो नमो नमः आसन्दानेभ्यः प्रतिदधानेभ्यस्तभो नमो नमः आदित्यभ्यो वृषभ्यस्तभो नमो नमो किजभ्यो विद्यभ्यस्तभो नमो नमः आदीनेभ्यस्तयानेभ्यस्तभो नमो नमः स्तवभ्यो जागर्भ्यस्तभो नमो नमः श्रेष्ठभ्योधावभ्यस्तभो नमो नमः सभाभ्यस्तभापतिभ्यस्तभो नमो नमो श्वेभ्यो वादिभ्यस्तभो नमः जातिनीभ्यस्तभो नमो नमो गणाभ्यस्तभुम्भदेभ्यस्तभो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यस्तभो नमो नमो प्राणेभ्यो प्राणविभ्यस्तभो नमो नमो धनेभ्यो गणपतिभ्यस्तभो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्तभो नमो नमो माध्याक्षुल्लकेभ्यस्तभो नमो नमो रतिभ्यो रथेभ्यस्तभो नमो नमो रथेभ्यो रथपतिभ्यस्तभो नमो नमः सेनाभ्यस्तभो नमो नमः शत्रुभ्यः सङ्ग्रहेतृभ्यश्चभो नमो नमस्तक्षभ्यो सकालेभ्यश्चभो नमो नमः पुरायभ्यस्तस्मादेभ्यश्चभो नमो नमः पुष्टिष्टेभ्यो नादेभ्यश्चभो नमो नमः ईशगुरुभ्यो नमस्भ्यश्चभो नमो नमो मृगैभ्यस्पतिभ्यश्चभो नमो नमः श्वभ्यापतिभ्यश्चभो नमः भवादितरुद्राणि च नमः शर्वाणि च नमः हृदयाय च नमो नीलगिरिवाय च निकण्ठाय च नमः प्रवर्तिने च व्युत्पदेशाय च साक्षाय च सतधन्मने च नमो गिरिजाय च विष्णुवाय नमो वैष्णवाय च नमो हर्षाय वामनाय च नमो लोके नमोदिव्यते नमो भाय च नमोर्ध्वने च नमो गिर्याय च प्रथमाय च नमानकयाय नमः श्रीयाय च श्रीयाय नमः ऊर्जाय च पुण्याय च नमः श्रोधस्याय च श्रीयाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च नमो मध्यमाय च अवगर्भाय च नमो जघन्याय च पुत्रयाय नमः सोऽध्याय च विद्याय च भोजाभ्याय च क्षेत्याय च नमः पूर्वजाय च नमः श्रोत्याय च वसाध्याय च भोगन्याय च कक्ष्याय च नमः श्रवाय च पतिश्रवाय च नमः आतुषेणाय च आसुरधाय च नमः सोराय च अवभिन्धते च नमो बिल्बिडे च भूतने च नमो बिल्बिडे च कमतने च नमः श्रोताय च सुखेनाय च नमो दुःखाय च हरियाय च नमो धृष्णवे च पुरुषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिने तीक्ष्णे च वेदाय च नमः स्वाहाय च धर्मणे च नमः स्तुत्याय च धनमिको साक्ष्याय च नमः काच्याय च नेत्याय च नमः स्तुत्याय च सहस्याय च नमो नाद्याय च वैकुण्ठाय च नमः पूज्याय च भट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईन्द्रियाय च भक्त्याय च नमो वाद्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राणि च रुणाय च नमः शृङ्गाय च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अग्रे नाहनीयते च नमो वृक्षेभ्यो हरिकेतेभ्यो नमः साराय च नमः शम्भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः नित्याय च कूल्याय च नमः भार्याय च नमः प्रतरणाय च नमः आदार्याय च लाद्याय च नमः सुष्प्रियाय च भेन्याय च नमः सिगत्याय च प्रभात्याय च नमः इन्द्रियाय च मत्स्याय च नमः किलाय च तेनाय च नमः कवर्तिने च भवत्याय च नमः गोष्ठ्याय च गुरुप्रियाय च नमः स्तल्प्याय च वेद्याय च नमः काच्याय च गम्भरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पाकुसव्याय च रजस्याय च नमः सुष्याय च नमो लोप्याय च लोलप्याय च नमः ऊर्जाय कूर्म्याय च नमः कर्ण्याय च पट्टभिद्याय च नमो पकुरमानाय च विघ्नते च नमः क्षेत्रते च प्रक्षित्रते च नमो वक्किरिकेभ्यो देवानागो पूर्वयेभ्यो नमो निषेधेभ्यो नमो विष्णुभक्तेभ्यो नमः आधारेभ्यो नमः भक्तेभ्यः द्रापे अंधदस्मदे दर्घण्डीलोहिता येषां पुरुषाणां येषां बहूनां पापयं रोमो येषां किञ्चनामोदौ जाते प्रतिभा नमो शिवां स्वाहेति शिवा रुद्रस्य वेदिनी प्रियामामुदीपते यमां भद्राय भवते भक्तिने विजयपीराय प्रभरामे वशं यथा नश्यमदे दुष्मदे विश्वं पुष्पङ्ग्रामे रसमनारं रुडानो रोमये विजयपीराय प्रभरामहे वशं यथा नश्यमदे दुष्मदे विश्वं पुष्पङ्ग्रामे रसमनारं रुडानो रुद्रोतरो वैष्णवक्षेत्रीराज सुम्नमस्तेदे अस्तु रक्षा च नोदिदेव भूष्यथा च नश्यर्म यच्छत्पुरुषाः स्वयं सुतङ्कर
तदन्त्यमानं मृगन्न भीम पात्रभग्नौ रुणाचरित्रेण धस्तवानो अन्यन्ते हस्मनो बन्धुसेनाः परिणो रुद्रस्य हेतुरुणक्वद्वेदस्य दुर्मुद्रकायोः अवस्थिरा भगवद्यस्तनुष्वमेव स्तोकायरजायरुणया वेदिष्टमतमतमधिगोणं सुमना भव परमे वृक्षादिसंसिधादिमुत्सुम्पकानां विकिरदविलोहितनमस्तेऽस्तु भगवः यास्ते सहस्रकं ध्यातयोन्यवस्तनो बन्धुताः सहस्राणि सहस्रदावाहुवस्तु हेतयः पात्रापीजानो भगवः पराजीनामुखाकृति सहस्राणि सहस्रतोये रुद्रादिभूम्याः तेषाकत्वास्त्रयोजने वदन्वाणि जन्मदे अस्मिन्महत्यन्नवे तरन्ते भवानि नीलग्रीवादिकण्ठाः सर्वाधात्ममाजनाः नीलग्रीवादिकण्ठाः ये ये भूतानामतिजातकभक्तिनः ये विद्यन्ते दुर्लोचनानो ये ये दीर्घानि प्रजन्ते सुकामन्तो निषज्ञनः ये तावन्तस्य पूजाचरितोत्रागतस्थिरे तेषां सहस्रयोजने वृधन्वादन्मदे अस्मिन् महत्यन्नवे तरिष्टे भवानि नीलग्रीवादिकण्ठाः सर्वा अधाक्रमाजनाः नीलग्रीवादिकण्ठा देवकुं रुद्रा उपसृताः ये वृक्षेण तस्मिन्नीलग्रीवा ये भूतानामतिजातकवर्तिनः ये दुर्विध्यन्तिमात्रे दुर्लोचनानो ये वधामदरक्षयवदाजितः ये दीर्घानि प्रजनन्ते सुकामन्तो निषज्ञनः ये एतावन्तस्य पूजाकृतश्चरितोत्रागतस्थिरे तेषां सहस्रयोजने वदन्वाणि जन्मदे नमो दुःखेभ्यो ये पृथिव्याये पुरुषमितमस्ते भोगप्राजेर्दक्षिण यतप्रतीचेर्दशो ये हेतुशोभवास्तेभ्यो नमस्ते नो मृडयङ्कते दिस्वोच्चनोक्ते चितं भोजं भेददामि प्रियम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं यो रुद्रो हग्नं यो यो रुद्रो विश्वा भुवना विवेक तस्मै रुद्राय नमोऽस्तु ॐ शान्तिः अग्ना विष्णु सजो देवावर्धन्त भाग्यरः जुम्रेर्वाजे विरागतं वागश्च मे प्रथमश्च मे प्रियश्च मे प्रतिष्ठ मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे स्वागश्च मे श्रावश्च मे चितिश्च मे ज्योतिश्च मे सुमश्च मे प्राणश्च मे भानश्च मे व्यानश्च मे सुश्च मे युक्तश्च मे आधीतश्च मे वाक्च मे